जगत वन्दे जगत्कारणं वन्दे पन्नप्रभूषणं मृगधरं वन्दे पशुनां पतिं वन्दे सूर्यशशाङ्कमहिनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम् ॐ मृत्युञ्जयाय रुद्राय नीलकण्ठाय शम्भवे अमृतेशाय शर्वाय महादेवाय ते नमः नमस्ते भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय श्रीकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय महादेवाय नमः ॐ नमः शम्भवाय च मयुभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ तिम्बकं यजामहे नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दागिनीसलिलचन्दनचर्चिताय नन्दीश्वर प्रमथनाथमहेश्वराय य तस्मै मकाराय नमः शिवाय शिवाय गौरी वदनाद्य सूर्याय लक्षाध्वरनाशकाय श्रीनेलकण्ठाय वृषध्वजाय तस्मै शिखाराय नमः शिवाय वशिष्य कुम्भोद्वगौतमाय मुनीन्द्रदेवार्चितशेखराय चन्द्रागवेश्वा य तस्मेयकाराय नमः शिवाय पञ्चाक्षरमिदं पौण्यं यः पठेत शिवसन्निधौ शिवलोकमवाप्ते शिवेन सह मोदते